भगवद्गीते अथ सप्तदशोऽध्यायः 19 श्लोकम्। मूढग्राहेणात्मनो यत्पीडया क्रियते तपः परस्योसाधनार्थं वा तत्तामसमुदाकृतं धातव्यमिति यद्दानं दीयते नोपकारिणे देशकाले च पात्रे च तत्तानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदे च काले यद्दानम् अभात्रेयश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाकृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदा च यज्ञा च विहिता पुरा तस्मादोमित्युदाकृत्य यज्ञदानतपक्रियाः प्रवर्धन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यनभिषन्दाय बलं यज्ञतपक्रियाः दानक्रिया च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रचस्ते कर्मणि तथा सच्चप्तपाठयुज्यते यज्ञे तपसि दाने च स्थितिस्ततिः सूच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अशुद्धया कृतं दत्तं तपस्तप्तं कृतं च यत् अशदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।